व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिगरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति पटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः समेऽपि सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति पटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः। समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। पूर्वदिने महाभाष्यव्याख्यानसमये या चर्चा सञ्जाता यत् अव्यववृत्तस्य अवयवस्य अवयाश्रो विधिर् न भवति। एतस्मिन् विषये विचारः सञ्जातः। तत्र अव्यपवृत्तम् अव्यक्तम् इत्यस्य भेदः इत्यर्थः तत्र कृतः वर्तते। अव्यपवृत्तस्य इत्यस्य अर्थः भवति अभिन्न बुद्धि विषयस्य एकत्वालम्बन ज्ञानग्राह्यस्य समुदायस्य एवं रूपेण अर्थः तादृशः क्रियते। अत्रोक्तं भगवता भाष्यकारेण यत्र असंभवः तत्र अपवृत्तस्य अवयवस्य ग्रहणं न भवति, व्यपवृत्तस्य तु ग्रहणं भवति। लोके वेदेऽपि तादृशः दृश्यते। यथा तैलं न विक्रेतव्यम् इति निषेधः भवति, घृतं न विक्रेतव्यम् इति निषेधः भवति। तत्र व्यववृत्तं तैलं न विक्रीयते, घृतं न विक्रीयते, किन्तु अव्यववृत्तं गावः सर्षपाश्च विक्रीयन्ते। एवमेव लोमनखं यच्छिन्नं लोमं वर्तते, यच्छिन्नं नखं वर्तते, तस्य स्पर्शनं विधाय यतोहि तद् व्यववृत्तं भवति, भिन्नं भवति, तस्य स्पर्शनं क्रियते चेत् तर्हि शौचं कर्तव्यं, स्नानादिक्रिया क्रियते, या वस्त्रप्रक्षालनादिकं क्रियते, वस्त्रपरिवर्तनादिकं क्रियते। किन्तु शरीरस्थं यन्नखं भवति, शरीरस्थं यत् केशं भवति, तस्य स्पर्शने काचित् शौच व्यवस्था शास्त्रैः न कृता वर्तते। तत्र स्वेच्छा भवति, तस्य हस्तप्रक्षालनमपि कर्तुं शक्यते, नापि कर्तुं शक्यते इति एवं प्रक्रिया अस्ति। अत्र प्रश्नः भवति यत्र तर्हि व्यपवर्गोऽस्ति तत्र कथं तत्र ग्रहणं स्यात्, कुत्र व्यपवर्गः वर्तते, क्वच व्यपवर्गोऽस्ति, एवं भूताः प्रश्नाः आयान्ति। तद्विषये भगवान् भाष्यकारः कथयति सन्ध्यक्षरेषु। सन्ध्यक्षराः ये असन्ध्यक्षराणि यानि सन्ति तत्र एकः तत्र प्रश्नः भवति, उच्चारणे स्वरूपं तेषां तादृशम् आगच्छति। व्यपवृत्तस्य अपव्यवृत्तस्य यथा ए ओ इत्युच्चार्यते चेत् तर्हि ए इति अव्यपवृत्तस्य अकारस्य इकारस्य
ए इत्यत्र ओ इत्यत्र अकारस्य उकारस्य अव्यपवृक्तत्वेन श्रवणं भवति। किन्तु यदा ऐ इत्युच्चार्यते औ इत्युच्चार्यते तथा अ इ ऐ आ उ औ एवं रूपेण तत्र व्यपवृक्तस्य उच्चारणं भवति। तेन किं ज्ञायते यत् ए ओ इत्यत्र यत्र अव्यपवर्गस्य स्वरूपस्य ग्रहणं भवति तत्र तु वर्णाश्रयः विधि न भवितुमर्हति। किन्तु यत्र व्यपवृक्तस्य ग्रहणं भवति यथा ऐ इत्यत्र औ इत्यत्र ऐ इति उच्चार्यमाणे अ इत्यस्य इ इत्यस्य पृथक् पृथक्तया श्रवणं भवति। केचन ऐ इति उच्चारयन्ति अ इत्युच्चारणं तत् अशुद्धम् उच्चारणं वर्तते। ऐ इत्युच्चारणम् औ इत्युच्चारणम् इति भाष्यकारोऽपि वदति। क्वच व्यपवर्गोऽस्ति संध्यक्षरेषु व्यपवर्गोऽस्ति। संध्यक्षरेषु इति कृत्वा सर्वेषु संध्यक्षरेषु नास्ति। एवं रूपेण कैयटः तत्र कथयति ऐ औ इत्यत्र हि स्फुटः अकार प्रतिभाषोऽस्ति एवं रूपेण कैयटः प्रतिपादयति। तथैव उद्योतकारः प्रतिपाद्यति एङ्गोः संश्लिष्टावर्णत्वेन विवर्गस्य अस्पष्टत्वात् संध्यक्षरग्रहणम् ऐजभिप्रायम् इत्यर्थः। अर्थात् तत्र एओ इत्यत्र एङ्गोः संश्लिष्टावर्णत्वेन व्यपवर्गस्य अस्पष्टत्वात् कथयति। तत्र स्पष्टं नास्ति व्यवर्गत्वं। किन्तु ऐ इत्यत्र व्यवर्गं स्पष्टं वर्तते। व्यवर्गः स्पष्टः अस्ति। समाद्धेतो तत्र व्यपवर्गस्य अकारस्य ग्रहणं भवितुमर्हति। तत्र किं स्यात् अर्थात् तत्र संध्यादौ दोषः स्यादेव। तत्र ग्रहणं कथं न भविष्यति इति प्रश्नः। एतस्य समाधानं भगवान् भाष्यकारः करोति। ततः पूर्वं कात्यायनः एकं वार्तिकम् अत्र उपदिशति। संध्यक्षरेषु विवृतत्वात्। विवृत विषये तावत् अनेके भेदाः कथिताः सन्ति। शिक्षा ग्रन्थेषु तथा कथितमस्ति। अत्रापि तथैव कथितं वर्तते। कथम् एतत् विषये विचारयामः। तत्र एवमस्ति किल तत्र एवमस्ति यतो हि ह्रस्वः अकारः संवृतः प्रक्रियादशायां तु तस्य विवृतः भवति। दीर्घः आकारः विवृततरः अपि कथ्यते। प्लुतः तत्र विवृत तदपेक्षया विवृतः कथ्यते इति तत्र प्रतिपादितं वर्तते। एवं अय्यौ इति विवृततरौ इति सर्वत्र प्रतिपादितं प्रायः। एतस्य विषये भूयान् विचारः वर्तते। अनन्तरम् एतद्विषयेपि कथयिष्यामि। यदा प्रत्याहारान्निकस्य सम्पूर्णता भविष्यति तदा केषां वर्णानां कीदृशं स्वरूपं वर्तते शिक्षाग्रन्थेष्वपि एतस्मिन् विषयेपि प्रतिपादयिष्यामि अनन्तरम्। अधुना संध्यक्षरेषु विवृतत्वात् इति भगवान् तत्र कात्यायनः वदति। तस्य विषये आचार्याः पतञ्जलयः कथयन्ति यदत्र अवर्णं विवृततरं तत् अन्यस्मात् अवर्णात्। अर्थात् अयुण् घटकः यः अवर्णः तत्र उपदिष्टः वर्तते तस्मात् अयं यः अवर्णः वर्तते ऐ घटकः औ घटकः सः विवृततरः वर्तते। अतएव यदत्र अवर्णं विवृततरम् अन्यस्मात् अवर्णात् इति कथनं वर्तते। अर्थात् येऽपि इवर्णो वर्णे विवृतरे
एवमेव इते अन्याभ्याम इवर्णो वर्णाभ्याम अर्थात अयुण इत्यत्र यः इवर्णस्य पाठः वर्तते उवर्णस्य पाठः वर्तते ताभ्याम इवर्णो वर्णाभ्याम अत्र ऐ घटकः तत्र ऐ इत्यत्र तत्र वर्तते अवयवत्वेन इकारः औ इत्यत्र उकारः तो ताभ्याम इवर्णो वर्णाभ्याम एतौ विवृततरौ वर्णौ वर्तेते अत्र अवर्णम् इति नपुंसकमुच्चारणं भगवता भाष्यकारेण कृतम् अनेन ज्ञायते वर्णशब्दः पुल्लिङ्गोऽपि भवति नपुंसकलिङ्गोऽपि भवति यदत्र अवर्णं विवृतरं तस्मात् अन्यात् अवर्णात् येऽपि इवर्णो वर्णे विवृततरे ते अन्याभ्याम इवर्णो वर्णाभ्याम एव रूपेण अत्र नपुंसकस्य उच्चारणं कृतं वर्तते अनेन इत्थं नास्ति यत्र वर्णशब्दः सर्वत्र नपुंसकलिङ्गः एव वर्तते नपुंसकलिङ्गोऽपि वर्तते पुल्लिङ्गो वर्तते अवर्णः इत्यपि भवति अवर्णम् इत्यत्र भवति एवं रूपेण भाष्यकार प्रयोगेण गृह्यते तो एवमेव अत्र किमस्ति अर्थात् अत्र ऐ औ घटकः यः अकारः सः विवृत्तरः एवमेव इवर्णः उवर्णः विवृततरौ तेन अन्येन अवर्णेन एतद् घटकस्य अवर्णस्य अन्येन इवर्णेन एतद् घटकस्य इवर्णस्य अन्येन वर्णेन अन्येन इ उवर्णेन एतद् घटकस्य उवर्णस्य ग्रहणमेव न भवितुमर्हति कथं प्रयत्नभेदात् इति तात्पर्यम् तो प्रयत्न भेदात एतस्यापि ग्रहणं न भवितुमर्हति यदत्र अवर्णं विवृत्तरं तत् अन्यस्मात् अवर्णात् येऽपि इवर्णो वर्णे विवृत्तरे ते अन्याभ्याम इवर्णो वर्णाभ्याम अनेन किम् आयातम् अनेन इत्थमेव आयातं यत् एतद् घटकस्य अवर्णस्य इवर्णस्य उवर्णस्य वा ग्रहणं तैः इवर्णैः उवर्णैः न भवितुमर्हति प्रयत्नभेदात् प्रयत्नभेदात् तद् ग्रहणं न भवति तत्र कश्चन दोषः नास्ति इत्यर्थः एकं समाधानम् अथवा पुनर्न गृह्यन्ते यतोहि तत्र यः प्रश्नः पूर्वोपस्थापितः यत् वर्णैकदेशा वर्णग्रहणेन गृह्यन्ते एवं तत्र कश्चन तत्रैव कथा अथवा पुनर्गृह्यते अर्थात् वर्णैकदेशा वर्णग्रहणेन न गृह्यन्ते इति अपरः पक्षः वर्तते एतस्मिन् पक्षे कः दोषः एतस्य विचारः करणीयः कात्यायनः प्रतिपादयति अग्रहणं चेत् नुड् विधिलादेश विनामेषु ऋकारग्रहणम् अर्थात् वर्णैकदेशा वर्णग्रहणे न गृह्यन्ते चेत् तर्हि यत्र नुड् विधानं भवति यत्र लादेश विधानं भवति यत्र णत्वं भवति तत्र दोषस्य तत्र ऋकारग्रहणं करणीयं सर्वत्र विनाम इत्यस्य अर्थः भवति अणत्वं विनाम इति अणत्वस्य संज्ञा वर्तते प्राचीनेषु अतएव सः शब्दः अत्र तथा गृहीता कात्यायनेन अग्रहणं चेत् नुड् विधि लादेश विनामेषु ऋकारस्य ग्रहणं कर्तव्यम् इति भगवान् भाष्यकारः प्रतिपादयति तो नुड् विधि कुत्र भवति तस्मान् नुड् दिहलः इति सूत्रं वर्तते दीर्घीभूतात् अकारात् परस्य दीर्घीभूतात् अभ्यासात् अकारात् परस्य द्विहल भूतस्य धातोः नुडागमः स्यात् इति तत्र सूत्रार्थः वर्तते यथा तथा आनर्च् इति भवति तो आनर्च् इत्यत्र तु दोषः तथा न भवति यतोहि तत्र अकारः वर्तते किन्तु अत्र ऋथ धातुः वर्तते तो आनर्ध आनृधतु आनृधु ऋधातु इत्यस्य तत्र रूपं चलति तो द्विवचने प्रथम पुरुष द्विवचने आ ऋधु इत्यवस्था भवति
अत्र द्विहलभूतः धातुः नास्ति, अतः अत्र नुड् न भविष्यति। तर्हि आर्धु इति रूपं स्यात्, आनृधुतुः इति रूपं स्यात्, आनृधु इति रूपं न स्यात्। अतएव अत्र यदा तत्र तत्र वर्णैकदेशाः, वर्णेषु वर्णैकदेशाः गृह्यन्ते इति नियमः स्वीक्रियते, तत्र ऋकारे यः रेफः तद्वर्णमादाय धकारवर्णं चादाय द्विहलभूतस्य धातोः रिध इत्यस्य सत्वात् तत्र दीर्घभूतात् अकारात् परस्य द्विहलभूतस्य धातोः रिध इत्यस्य लुडागमः स्यात्, आनृधुः इति रूपस्य सिद्धिः स्यात्। किन्तु चेत् ग्रहणं न क्रियते तर्हि अत्रापि ऋकारस्य ग्रहणं करणीयं भवति इति अयं दोषः। एवमेव यस्य पुनर्न गृह्यते तत्र एतत् समाधानं वदति, यस्य पुनर्न गृह्यते द्विहलः इत्येव तस्य सिद्धः। यस्य पुनर्गृह्यन्ते यथा अस्माभिरुक्तम्, अर्थात् यस्य पक्षे तत्र वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति पक्षात् यस्य वर्तते तत्र द्विहलः इति मत्वैव सिद्धं भवति इति पूर्वस्माभिः प्रतिपादितम्। भगवान् भाष्यकारः एतस्य विषये प्रतिपादयति, यस्यापि न गृह्यन्ते तस्यापि एष न दोषः। अर्थात् वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते इति यस्य पक्षः वर्तते तस्य विषयेपि दोषः नास्ति। कथं? द्विहलग्रहणं न करिष्यते, तस्मात् न्युड् द्विहलः इति सूत्रे द्विहलिग्रहणस्य आवश्यकता एव नास्ति। केवलं दीर्घभूतात् अकारात् परस्य धातो नुडागमः स्यात् इत्येव सूत्रं भविष्यति। तदा द्विहल ग्रहणं चेत् न क्रियते तर्हि अठ धातुः वर्तते। अत्रापि आनटुः आनटुः इति रूपं स्यात्, यतोहि तत्र तु आटुः इति रूपं भवति। कथं सिद्ध्येते एतद्? यत्र हि दीर्घभूतात् अकारात् परस्य अत् आदि सूत्रेण अकारस्य दीर्घः भवति, अनन्तरं तत्कार्यं स्यादेव। तदा उच्यते यदि निक्रियते आटुः आटुरित्यत्रापि प्राप्नोति, अश्नोति ग्रहणं नियमार्थं भविष्यति। श्नोतेरेव अवर्णोपधस्य नान्यस्य अवर्णोपधस्य इति। तस्मात् न्युड् द्विहलः इति सूत्रस्य अनन्तरम् अश्नोस्तेश्च इति सूत्रं वर्तते। तेन आनश आनशतुः आनशुः इति रूपं भवति। अश भक्षणे धातुः वर्तते, अश्प्राप्तो अश्नोति, या तत्र अश्नोति अश्नुते इति रूपं तत्र प्रचलति। अशौ व्याप्तिरपि वर्तते। अयं धातुः तत्र स्वादिगणे पठितः वर्तते। तो तत्र अश्नोस्तेश्च इति यत् सूत्रं वर्तते, एतत् सूत्रं तत्र व्यर्थी भूव्याप्ति। व्यर्थं कथं भवति? तस्मात् न्युड् द्विहलः अत्र द्विहलः न क्रियते, तो तस्मात् नुट् इत्येव सूत्रं स्यात्। तो तेनैव सूत्रेण अशधातोरित्यत्रापि नुडागमः स्यादेव, एतत् सूत्रं व्यर्थं स्यात्। व्यर्थं सत् कल्पयति यत् अवर्णोपधस्य नुडागमः चेत् तर्हि अश्नोतेरेव अवर्णोपदेशस्य अवर्णोपधस्य नान्यस्य। तेन द्विहल भिन्नाः ये धातवः सन्ति अकारोपधाः, तेषां ग्रहणमेव न स्यात्। तर्हि आटुः आटु इत्यत्र न कश्चन दोषः, आनृधुः आनृधुः इत्यत्रापि तत्र स्यादेव नुडागमः, न कश्चन दोषः भवति। एवं रूपेण तत्र
यह दोषः पूर्वं प्रदत्तः नुड्विधिरूपः सः वारितः। लादेशे च आकार ग्रहणं कर्तव्यम्। लादेशे इत्यत्र लादेशत्वेन तत्र तिप्तसित् इत्येतेषां ग्रहणं नास्ति। लादेश इत्यत्र ऋकारस्य स्थाने रकारस्य स्थाने यः ल विधानं भवति स लादेशः। ल रूपः आदेशः लादेशः, न तु लस्थानिकः आदेशः लादेशः इति तात्पर्यं तस्य भवति। ल रूप आदेशः इति लादेशः, या ल एव आदेशः इति लादेशः। एवं रूपेण तत्र लादेश शब्दस्य व्याख्या करणीया भवति। लादेशे च ऋकारग्रहणं कर्तव्यम्। केन सूत्रेण लादेशः होति? कृपो रोलः इति सूत्रेण। अत्रापि यतोहि कृपा रेफस्य लकारः भवति इत्यर्थः तस्य आयाति, अतः तत्र ऋकारग्रहणं करणीयम्। एतत् ऋकारस्य स्थानेपि लकारः स्यात्। पूर्वं किम् आसीत्? यदा वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति नियमः आसीत्, या अयं पक्षः वर्तते तस्मिन् पक्षे ऋकारघटकः यः रेफः तस्य स्थाने लकारः भविष्यति, न कल्पते इति रूपं स्यात्, कृप इति रूपं भवति कृप इत्यत्रापि। तो तर्हि अत्रापि ऋकारग्रहणं करणीयम्। यहापि यथा स्यात् क्लिप्तः क्लिप्तवान् इत्यत्र, अत्रापि अर्थात् लकारादेशः स्यात्। यस्य पुनर्गृह्यन्ते रो इत्येव तस्य सिद्धम्, अर्थात् यस्य मते या यस्य एवं भूता सिद्धान्तः यत् वर्णाः वर्णैकदेशेन तत्र वर्णाः वर्णेषु वर्णैकदेशाः वर्णान्तरसमानाकृतयः अव्यवग्रहणेन गृह्यन्ते, एवं रूपेण तत्र स्वरूपं स्यादेव। भाष्यकारः तस्यापि समाधानं वदति, यस्यापि न गृह्यन्ते तस्यापि न दोषः। अर्थात् यस्य मते वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते तस्य मतेपि एषः दोषः नास्ति। कथं नास्ति? अर्थात् ऋकारोपि यत्र निर्दिश्यते, कृपो रोलः इति सूत्रे ऋकारोपि स्वतः एव निर्दिष्टः वर्तते। कथं निर्दिष्टः वर्तते? यद्यपि अयं विषयः पूर्वं समागतः, अभिव्यक्तिको निर्देशः कृप उः रः लः इति। कृप इत्यत्र अभिव्यक्तिकः निर्देशः, तत्र काचन विभक्तिर्नास्ति, षष्ठ्यन्तः यद्यपि सा शब्दः। तो अत्र अभिव्यक्तिकः निर्देशः कृपः उः, अर्थात् कृप घटकस्य तत्र ऋकारस्य स्थाने रेफस्य स्थाने कृपः उः। कृपः उर्ति इत्यस्य किं तात्पर्यम्? अर्थात् कृप घटकः यः ऋकारः उभधाभूतः, यः ऋकारश्च यः रेफश्च तस्य स्थाने लः भवति। एवं रूपेण कृपोरोलः इति सूत्रं वर्तते, कृप उरलः इति। अनेन किम् आयाति? अनेन ऋकारस्य स्वतः निर्देशात् ऋकारस्य स्थाने लकारः भविष्यति, तदर्थं ऋकारग्रहणं कर्तव्यम्। अथवा उभयतः स्फोटमात्रं निर्दिश्यते, रश्रुतेर्लश्रुतिर्भवति। अत्र स्फोटमात्रं निर्दिश्यते इत्यस्य किं तात्पर्यम्? एतस्य तात्पर्यं वर्तते यत् अत्र जातिस्फोटः संपूर्णस्य पदादेशस्य स्वरूपं भवति। अन्यथा किं स्यात्? शब्दानां तत्र तथा एव रूपेण तत्र अभावे लोपादिकार्ये तत्र आदेशे आगमादिकार्ये कृते सति शब्दानां तत्र अनित्यत्वं सिद्ध्येत्। अतएव तत्र अनित्यत्ववारणाय शब्दानां तत्र नित्यत्व स्थापनाय भगवान भाष्यकारः कहते उभयतः स्फोटमात्रं निर्दिश्यते, अर्थात् स्थानिषु अपि स्फोटः, आदेशेषु अपि स्फोटः, तेन रसूत्रेर्लसूत्रिर्भवति। एवं रूपेण तत्र पदादेशः सर्वे सर्वपदादेशाः दाक्षीपुत्रस्य पाणिनेः
एक देश विकारेतु नित्यत्व नोपपद्यते इति अग्रे भगवान् भाष्यकारः स्वयमेव कथयिष्यति। तस्यैव संकेतः अनेन विचारेण क्रियते। स्फोटमात्रं निर्दिश्यते, रसुते लसुत्रे भवति। अर्थात कृप इत्यस्थाने क्लृप इति भवति, रि इत्यस्थाने लृ इति आदेशः भवति, रो स्थाने इत्यत्र लो इति आदेशः भवति। एवं रूपेण कश्चन विचारः भाष्य भगवता भाष्यकारेण अत्र विहितः वर्तते। अतएव तथा वदति। अत्र स्फोट इति शब्दस्य तात्पर्यं किम्? तत्र नागेशभट्टः कथयति, वस्तुतः स्फोट एव श्रोत्रग्राह्यः वायुनिष्ठरत्वादिना च तस्याभिव्यक्तिः एवं च साक्षात् रत्ववतः अभावेन कल्पते इत्यत्रापि अप्रवृत्तस्य वैयर्थ्यापत्तिः एनं च रेफाभासिनः स्फोटस्य प्रसंगे लकाराभासः स्फोटः इत्यर्थः। अनेन प्रतिपादयति नागेशभट्टः भगवतः भाष्यकारस्य तात्पर्यं, यत्र यः ध्वनिः अस्माभिः वैखरी ध्वनिः उच्चार्यते तेन ध्वनिना गृहीतः सः शब्दः तस्मात् अभिव्यक्तः यः शब्दः सः स्फोटात्मकः भवति। तत्र रत्वाविभासनः स्फोटस्य प्रसंगे लकारावभासः स्फोटः भवति। एवं रूपेण रश्रुतेः लश्रुतिर्भवति इत्यस्य तात्पर्यं सम्यक्तया प्रतिपादितं वर्तते। एवं रूपेण अत्र विचारः सञ्जातः। अतः तत्र लादेश विधान विषयेपि, अर्थात कृपोरोलः इति सूत्रेण लादेश विधान विषयेपि ऋकार ग्रहणस्य आवश्यकता नास्ति। अपरः आक्षेपः वर्तते, विना मे ऋकार ग्रहणं कर्तव्यम्। विना मे ऋकार ग्रहणं कर्तव्यम् इत्यस्य किं तात्पर्यम्? तत्र णत्व विधायकं सूत्रं वर्तते, रसाभ्यां नोणः समानपदे। समानपदे रकारात् परस्य षकारात् परस्य नकारस्य णकारः भवति। अत्रापि तथैव वक्तुं शक्यते, रकाराभ्यवहित परस्य नकारस्य नकारश्रुतौ नकारश्रुतिर्भवति। एवं रूपेण तत्र विचारः वक्तुं शक्यते। तेन किं भवति? अत्रापि यदा वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति नियमः वर्तते, तदा ऋकार घटकः यः रेफः तस्मात् परः यः नकारः तस्य स्थाने णत्वं भवति स्म। अत्र अन्यः पक्षः वर्तते, वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते इति पक्षः। तर्हि अत्र कथं स्यात्? तदर्थं तत्र ऋकारस्य ग्रहणं भवेत्, करणीयं येन मातॄणां पितॄणाम् इत्यत्र णत्वं स्यात्। यहापि यथा स्यात् इत्यस्य तात्पर्यम्। यस्य पुनर्गृह्यन्ते रसाभमित्येव तस्य सिद्धं, तत्तु प्रतिपादितम् अस्माभिः। एवम् अत्र ऋकारग्रहणस्य आवश्यकता वर्तते। न सिद्ध्यति यत्तद् रेफात् परं भक्ते तेन व्यवहितत्वान् न प्राप्नोति। अत्रापि उच्यते, यतो हि तत्रापि न भवितुमर्हति। रेफात् परं भक्तेः, यतो रेफस् तेन व्यवहितत्वात्, रेफस्य अत्र व्यवधानं भविष्यति। रेफस्य व्यवधानस्य तत्र सत्त्वात् कथमत्र नकारः स्यात्, नकारस्य णकारः स्यात् इत्युच्यते। तथा भगवान् भाष्यकारः कहते, मा भूदेवम् अडव्यवा इत्येव भवितव्यम्। ऋकारेण यथा दीर्घः गृह्यते एवं ऋकार भागोपि गृहीतः स्यात्, तेन अट्त्वेन एतस्य ग्रहणात् अत्र णत्वं सिद्ध्यति। अर्थात् तदा उच्यते न सिद्ध्यति।
वर्णैक देशा के वर्णेन गृह्यन्ते ये व्यपवृत्ता अपि वर्णा भवन्ति। अर्थात पितॄणाम् इत्यत्र मातॄणाम् इत्यत्र दीर्घे सति ऋकारद्वयं भवति। तेन प्रथमस्य ऋकारस्य स्थितिः या वर्तते तस्मात् परः साक्षात् नकारः नास्ति, मध्ये अपरस्य ऋकारस्य व्यवधानात् इति पक्षमादाय अत्र कथयति। तत्र आक्षेपपक्षी यत्र अत्र नत्वं न भवति व्यवधानसत्वात्। भाष्यकारः तस्य समाधानं वदति अडव्यवा इत्येव सिद्धम्। तो अडव्यवा इत्यस्य सिद्धिर्कथं स्यात्? यदा वर्णैकदेशा वर्णग्रहणेन गृह्यन्ते तदा तु स्यात्, अन्यथा न स्यात्। यदि तस्य ग्रहणमेव न स्यात्, अतएव न सिद्ध्यति। वर्णैकदेशा के वर्णग्रहणेन गृह्यन्ते ये व्यवृत्ता अपि वर्णा भवन्ति। विवृत्तार्थात् तेषां भेदः क्वचित् सिद्धः वर्तते, श्रुतौ वर्तते, तादृशः बोधः जायते तेन रूपेण। तदैव तस्य पृथक्तया ग्रहणं भवति। ये अव्यववृत्ताः वर्णाः सन्ति तेषां ग्रहणं वर्णैकदेश तत्र वर्णैकदेशः ते वर्णैकदेशः वर्णग्रहणीति न्यायेन तेषां ग्रहणं भवितुमर्हति। अत्रैव तथा प्रतिपाद्यते यच्चापि रेफात् परं भक्ते न क्वचिदपि व्यवृत्तं दृश्यते। अर्थात अत्र ऋकारे यह रेफः यस्य विषये भवन्तः कथयन्ति अत्र ऋकारे रेफः वर्तते, तो वर्णैकदेशा वर्णग्रहणेन गृह्यन्ते इति पक्षे तत्र ऋकारस्य तत्र ऋकारघटकस्य रेफस्तरणत्वं भवितुमर्हति। एतत् कर्तुं भवतः शोभनं नास्ति, न च तर्कसङ्गतं वर्तते। कथं न वर्तते? यतोहि यच्चापि रेफात् परं भक्तेः, यत्र रेफ भक्ति वर्तते, रेफात् परं भक्ति वर्तते, न तत् क्वचिदपि व्यववृत्तं दृश्यते। अर्थात् पृथक्तया तस्य ग्रहणं कुत्रापि न भवति। अतः अत्र कश्चन दोषः तत्र न भवितुमर्हति, तस्य ऋणत्वमेव न भवितुमर्हति। एवं तर्हि योग विभागः करिष्यते। अनन्तरं तत्र द्वितीयं समाधानं वदति भगवान् भाष्यकारः। एवं तर्हि योग विभागः करिष्ये रसाभ्यां नोणः समानपदे इति एकः तत्र ततः व्यवाय अट्कुप्पाङ् व्यय सूत्रं वर्तते। तत्र व्यवाय इति व्यवाये च रसाभ्यां नोणः भवति इति ततः अट्कुङ्वान्नुम् भी इति तृतीयः योगः। यद्यपि सूत्रद्वयं रसाभ्यां नोणः समानपदे अट्कुप्पाङ्नुम् व्यवायेपि इति सूत्रद्वयं वर्तते। अत्र व्यवाय अत्र अट्कुप्पाङ्नुम् व्यवायेपि इति सूत्रे तत्र योग विभागः क्रियते। प्रथमः योगः भवति रसाभ्यां नोणः समानपदे इत्येव सम्पूर्णं सूत्रं। द्वितीयः योगः भवति व्यवायेति, व्यवाये च रसाभ्यां नोणो भवति इति तस्यार्थः। ततः अट्कुप्पाङ्नुम् भी इति, अर्थात् अट्कुप्पाङ्नुम् एतैरेव व्यवाये रसाभ्यां परस्य न ऋणत्वं भवति इत्येतयोः अर्थः भवति। तो इदानीं किमर्थम्? अर्थात् तत्र प्रश्नः भवति अट्कुप्पाङ्नुम् भी इत्यस्य किं तात्पर्यं? व्यवाय इत्यनेनैव सर्वं सिद्धं भवति। तदा उच्यते नियमार्थम् एतस्य विधानार्थं तत्र रसाभ्यां नोणः समानपदे सूत्रं व्यवाय इति च योगः वर्तते। तृतीयः यः योगः अट्कुप्पाङ्नुम् भी इति योगः सः नियमार्थं भविष्यति। एतैरेव अक्षरसमाम्निकायै व्यवाये नान्यैः, अर्थात् अक्षरसमाम्नाये स्थिताः ये अट्कुप्पाङ्नुम् वर्तन्ते तेषां व्यवाये एव तत्र रसाभ्यां परस्य नकारषणत्वं भविष्यति, नान्यैः। अत्र किमस्ति? अत्र असवर्णत्वात् अनुपदेशाच्च, यतोहि यः दीर्घः ऋकारः तस्य ग्रहणम् अत्र न भवितुमर्हति अट्त्वेन। आकारादयः अपि तत्र अक्षरसमाम्नायिकाः तत्र तेन रूपेण यथा गृह्यन्ते, यतोहि तत्र यथा पूर्वम् अस्माभिः उक्तम् आसीत्
प्रत्याहारस्तद्वाच्य निरूढ़ा लक्षण तेन दीर्घादीनामपि अच्त्वेन ग्रहणं भवति। तर्हि ये येषां पाठः वर्णसमाम्नाय वर्तते ये च तेन रूपेण अनुमिताः सन्ति तेषां तथा ग्रहणं भवितुमर्हति। अतएव तत्र प्रदीपकारः कथयति आकारादयोपि अकारादिः प्रत्यायितत्वात् आक्षरसमाम्नायिकाः। एतस्य किं तात्पर्यम्? यत् दीर्घाकारादयः आकारादयः सन्ति एतेषामपि अकारादिभिः अकारिकारुकारादिभिः प्रत्यायितत्वात्। प्रत्यायित्वं कथं भवति? प्रत्याहारेषु तद्वाच्यवाच्य निरूढ़ा लक्षण इति रीत्या। यथा अण् प्रत्याहारः तद्वाच्यम् आ इ उ भवति, तत्र अवाच्यानि तत्र दीर्घादीनि एवं इवाच्यानि उवाच्यानि। अतः अणवाच्यवाच्यत्वं दीर्घादिष्वपि गच्छति एवं रूपेण दीर्घादिषु अच्त्वं सिद्ध्यति। तादृशरूपेण तत्र लक्षणं स्वीकार्यते। एवं तात्पर्यमादायैव अत्र कैयटः कथयति अकारादयोपि आकारादिभिः प्रत्यायितत्वात् अक्षरसमाम्नायिकाः। किन्तु येषां ये अवयवाः सन्ति यथा ऋक रि लृ इत्यपि ऋकारः इति तत्र ऋकारेण तत्र दीर्घः ऋकारः प्लुतः ऋकारः तस्य तत्र रूपेण तेनैव रूपेण यथा अकारादिभिः तत्र आकारादयः गृह्यन्ते एवं रूपेण ऋकारेणापि अन्ये ऋकाराः तेषां ग्रहणं भविष्यति, ऋकारादीनां ग्रहणं भविष्यति। किन्तु तद् घटकस्य रेफस्य लकारस्य च ग्रहणं न भवितुमर्हति इति तात्पर्यम्। भक्ति यतोहि तस्य प्रत्यायनं न भवितुमर्हति, कश्चन नियमः नास्ति इति एवं रूपेण तत्र विचारं विदधाति कैयटः। तस्यैव अनुमोदनं उद्योतकारो ददाति। अग्रे तत्र विचारः वर्धते यस्यापि न गृह्येन तस्यापि एष न दोषः आचार्य प्रवृत्तिर्ज्ञापयति भवति ऋकारात् न हणत्वं यदयं क्षोभनादिषु नृनमनं शब्दं पठति। किमेतस्य तात्पर्यम्? अर्थात् यस्य एवं भूतः सिद्धान्तः वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते एतस्मिन् पक्षेपि अयं दोषः न भवति। अर्थात् तत्रापि ऋकारात् परः यः नकारः तस्य णत्वं भवत्येव तत्र पृथक्तया ऋकारग्रहणस्य आवश्यकता नास्ति। कथं भवति? तदा उच्यते आचारप्रवृत्तिर्ज्ञापयति भवति ऋकारात् न हणत्वं यदं क्षोभनादिषु नृण शब्दं पठति। क्षोभनादिषु सूत्रं णत्वस्य निषेधं विदधाति। तत्र पूर्वसंज्ञा मगः रसाभ्यां नोणः समानपदे अट्कुप्पानुव्यवायेपि एवं भूतानि अनेकानि सूत्राणि णत्वविधानिकानि सन्ति। क्षोभनादिषु इति सूत्रं तस्य निषेधं विदधाति। क्षोभनादिगणपठिताः ये शब्दाः धातवश्च सन्ति तत्र रसाभ्यां परः यः नकारः तस्य णत्वं न भवति इति सूत्रं प्रतिपादयति। नृनमन शब्दः नृणां नमनम् इति नृनमनम् इति नृमन् शब्दः भवति, नृनमन शब्दः भवति। अत्र अयं शब्दः यद्यपि संज्ञावाची नास्ति, अतः पूर्वपदा संज्ञा मगः इति सूत्रेण तस्य प्राप्तिर्नास्ति। तत्र तथापि प्राप्तिर्न स्यात् यतोहि नृघटकः यः रेफः तस्य यदा वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते इति यः नियमः वर्तते तदा संज्ञात्वं तत्र स्वीकारेपि तत्र णत्वस्य प्राप्तिर्नास्ति। अतः अत्र प्राप्तौ सत्यां निषेधः यदा प्राप्तिरेव नास्ति निषेधः कथम् इति कश्चन प्रश्नः भवितुमर्हति। तत्रैव भगवान् भाष्यकारः कथयति यत् अत्रापि संज्ञा तत्र मंतव्या यतो यथा गंधर्वगानमिति सुवुत्पत्तेः पूर्वं समासे पीणत्ववारणाय अखंडपदे इत्यर्थक समानपदे इति मत्वा पदस्य अर्थबोधकस्यैव ग्रहणेन सखंडपत्वे क्षेपि असंज्ञायां णत्वस्य प्राप्तात् तत् छन्दश्रित इति
सूत्रस्य तत्र प्राप्तिर्नास्ति एवं रूपेण तत्र किमपि प्रतिपादनं वर्तते। तो अत्र ऋकारात् परस्य नकारस्य णत्वं कथमपि प्राप्तं भवति तस्य णत्वस्य वारणाय क्षुभनादिगणे नृनमन शब्दस्य पाठः वर्तते। अनेन ज्ञायते ऋकारात् परस्य नकारस्य णत्वं स्वतः एव भवति इति तत्र किञ्चित् ज्ञायते। भाष्यकारः तद्विषये तं दोषं परिहरति। नैतदस्ति ज्ञापकं विध्यर्थमेतस्यात् नार्नमनि अत्र नृनमनस्य अपत्यः पुमान् अपत्यं पुमान् नार्नमनिः अत्र अति इति सूत्रेण ञि प्रत्ययग्रस्यते नार्नमनिः इति भवति। एतस्य अत्र पाठात् आद्वृद्धौ सत्यां नार्नमनिः इति रूपं भवति। तो वृद्ध्यर्थमेतस्यात् एतस्य पाठस्य वैयर्थं तत्र नास्ति। यत्तर्हि तृप्नोति शब्दं पठति यतोहि तृप् धातोरपि पाठः वर्तते तत्र कथं स्यात्। अथ च यच्चापि नृणमन शब्दं पठति तत्र आक्षेपद्वयम् अत्र आगतम्। तृप्नोति इत्यापि उदाहरणं वर्तते। ऋकारात् परस्य नकारस्य णत्वस्य प्राप्ति यदा स्यात् तदैव क्षोभनादिषु निषेधः स्यात्। नृणमन शब्द विषये यद्यपि कथम तस्य विचारो विजाते इति वृद्ध्यर्थम एतत् सूत्रं वर्तते। तदा उच्यते नृणमन शब्देपि तत्र दोषः आपतते। कथम यतोहि तत्र वृद्धिरपि प्राप्नोति णत्वमपि प्राप्नोति। वृद्धिः या प्राप्यते तत्र सा इय प्रत्ययम् आदाय भवति। णत्वं यत् प्राप्यते तद् नृ घटकं ऋकारम् आदाय तत्र नमन घटकस्य नकारस्य णत्वस्य प्राप्ति भवति। तो बहिर्भूत निमित्तकत्वं बहिरंगत्वं अंतर्भूत निमित्तकत्वं अंतरंगत्वं इति रीत्या तत् वृद्धिः बहिरंगा भवति। यतोहि इय प्रत्ययम् आदाय सा प्रवर्तते। णत्वं यद् भवति तत्र केवल नृमन इति प्रकृतिम् आदाय वर्तते। अंतर्भूत निमित्तकत्वं तत्र आगच्छति। तो अंतर्भूतकस्य निमित्तकस्य तत्त्व सत्त्वात् णत्वे अत्र णत्वस्य अंतरंगत्वं वृद्धेः बहिरंगत्वं तिष्ठति। असिद्धं बहिरंगम् अंतरंगे इति परिभाषया तत्र णत्वे कर्तव्ये बहिरंगायाः वृद्धेः असिद्धत्वात् अत्र णत्व प्रवृत्तिरेव भवति। तद्वारणाय अयं प्रयत्नः क्षोभनादिषु च इति सूत्रे पाठः वर्तते इति भवति। एवं रूपं समाधानं भगवता भाष्यकारेण अत्र दत्तम्। अतः अनेन ज्ञायते ऋकारात् परस्य नकारस्य णत्वस्य प्राप्तिर्भवति। तद्वारणाय क्षोभनादिषु च इति सूत्रं चरितार्थं भवति। अनेन ज्ञायते एतस्य क्षोभनादिषु सूत्रे नृणमन इति शब्दस्य पाठात् इत्थं ज्ञातं भवति यत् ऋकारात् परस्य नकारस्य णत्वस्य प्राप्तिः भवति। तदर्थं पृथक्तया ऋकारग्रहणस्य आवश्यकता नास्ति एवं रूपेण प्रतिपादितम्। अथवा इत्यनेन तत्र भिन्नमपि समाधानं वदति भगवान् भाष्यकारः। अथवा उपरिष्टाद् योग विभागः करिष्यते ऋत नोणो भवति तदा छन्दस्य गृहात् ऋत इत्येव। किं तात्पर्यम् एतस्य भाष्यग्रन्थस्य? छन्दश्रितदवग्रहात् इति सम्पूर्णं सूत्रं वर्तते। एतत् सूत्रं सिद्धान्तकौमुद्यां तत्र तावत् अष्टमे अध्याये णत्व विषये समागतं वर्तते। यत्र पितृयाणम् इति रूपं साधितं वर्तते। छन्दश्रितवग्रहात् ऋकारान्तात् अवग्रहात् परस्य नस्य णः नृमणाः पितृयाणम् इति रूपद्वयं तत्र साधितम्। अत्रैव विषये भगवान् भाष्यकारः करोति
छन्दश्रीदवग्रहात् इति सूत्रे ऋत् इति पृथक् क्रियते। तस्य योग विभागः क्रियते। ऋतः इति योगः एकः योगः, छन्दस्यवग्रहात् इति द्वितीयः योगः। तत्र रसाभ्यां नोणः समानपदे इति सूत्रात् णोनः इति तत्र अनुवर्तते, समानपदे इत्यनुवर्तते। तेन ऋतः परस्य नकारस्य णकारः भवति समानपदे, एवं रूपेण कश्चन बोधः जायते। अनन्तरं छन्दसि अवग्रहात् इति सूत्रमायाति, अर्थात् छन्दस् विषये अवग्रहात् परादपि नकारस्य णत्वं भवति, अनेन ज्ञायते। तो अत्र अनेन योग विभागेन सर्वत्र स्वतः एव ऋकारात् परस्य नकारस्य णत्वं भविष्यति। तदर्थं पृथक्तया ऋकारग्रहणस्य आवश्यकता नास्ति। अत्र प्रश्नः कश्चन उदेति यत् क्षुभुनादिषु पाठसामर्थ्यात् ऋकारात् परस्य नकारस्य णत्वं भवति इति भगवता भाष्यकारेण साधितम्। पुनः अथवा इति प्रवृत्तेः कारणं किमस्ति, किमर्थम् अथवा इति पुनः अथवेत्यदिना पुनः समाधानं पृथक् समाधानं कथं दत्तवान् भगवान् भाष्यकारः इति कश्चन प्रश्नः उदेति। एतद् विषये किञ्चित् वक्तव्यम्। वस्तुतः सामर्थ्यात् णत्वविधानं यद्यपि कर्तुं शक्यते, किन्तु तादृश कार्य विधायकं किमपि पृथक्तया सूत्रं नास्ति। तो केवलं सामर्थ्यात् तथा व्यवहारे उचितं नास्ति। किमपि सूत्रमपि तथा स्यात् येन तस्य कार्यस्य विधानं भवति, अनन्तरं क्षोभनादिषु च तस्य निषेधः स्यात्। तो सामर्थ्यकल्पनापेक्षया साक्षात् विधानम् उचितं भवति इति कृत्वा अथवेति समाधानं तत्र भगवता भाष्यकारेण अत्र दत्तम्। यतो हि यत्र ऋतः इति योगः यदा क्रियते तत् पृथक्तया एकं सूत्रं भवति, ऋकारात् परस्य नकारस्य णत्वं भवति। अतएव तत्र वार्तिककारोऽपि तत्र वार्तिकं दत्तवान्, ऋवर्णान्नस्य वाच्यं। तो ऋवर्णान्नस्य वाच्यं यद् वार्तिकं वर्तते तद् वार्तिकम् एतस्यैव यो विभाग लभ्यार्थस्यैव प्रतिपादकं वर्तते। तेन यद्यपि वार्तिकरीत्या तथा समाधानं वक्तुं शक्यते ऋवर्णान्नस्य वाच्यम् इति वार्तिकेन तत्र ऋकारात् परस्य नकारस्य णत्वं भवितुमर्हति। किन्तु भगवान् भाष्यकारः एवं रूपेण सदैव चेष्टते, तथा व्याख्यानमपि विदधाति यत्र सूत्रकाररीत्यैव तस्य लक्ष्यस्य सम्यक् संसाधनं भवेत्। अतएव अत्र छन्दश्रिदवग्रहात् इति सूत्रे ऋत इति पृथक् योगं विधाय तथा व्याख्यानं करोति। ऋतः नोणो भवति छन्दस्य विग्रहात् इति द्वितीयं सूत्रं भवति। तेन कुत्रापि दोषः न भवति। अतएव इदमेव समाधानं सम्यक्तया सिद्धान्तसिद्धं भवति इति भगवतः भाष्यकारस्य प्रतिपादनेन इत्थं तत्र प्रतीयते। अपरः अपि आक्षेपः कश्चन अत्र आगायते। प्लुता वै च इदुतौ, अर्थात् प्लुत विधान विषये यतो हि एतत् तत्र पूर्वं प्रतिपादितं यत् ए ओ इत्यनयोः संध्यक्षरयोः घटकः यः अकारः इकारः उकारः सः अव्यपवृत्तः वर्तते। अतः तत्र वर्णाः वर्णैकदेशे वर्णग्रहणेन वर्णैकदेशाः गृह्यन्ते इति पक्षे पि
ए ओ घटकस्य अकारस्य उकारस्य उकारस्य वा ग्रहणं न भवितुमर्हति। किन्तु ऐ औ इत्यत्र अकारः इकारः उकारः व्यपवृत्ताः सन्ति इति तेषां तत्र वर्णैकदेशग्रहणेन ग्रहणं भवितुमर्हति इति पूर्वं समाहितं वर्तते। तया रीत्या यदा प्लुत विधानं भवति ऐ इत्यस्य औ इत्यस्य तर्हि तद् घटकस्य इकारस्य प्लुत विधानं भवेत्, उकारस्य प्लुत विधानं भवेत्, ऐकारस्य औकारस्य प्लुत विधानं न भविष्यति। तदा भवतु नाम कः दोषः स्यात्? तदा उच्यते यदा ऐ इत्यस्य प्लुत विधानं भवति, औ इत्यस्य प्लुत विधानं भवति, तो तत्र त्रिमात्रिकस्य ऐ इत्यस्य ज्ञानं भवति, त्रिमात्रिकस्य औ इत्यस्य ज्ञानं भवति। चेत् तद् घटकस्य इकारस्य उकारस्य च प्लुत विधानं भवेत्, तर्हि अत्र चतस्रः मात्राः श्रूयेरन् अयं दोषः। अतएव भाष्यकारः कति प्लुतौ ऐचः एव तत्र प्लुत विधानं स्यात्, तद्घटकस्य इदुतौ विधानं न भवेत् इदुतो इति। एतच्च वक्तव्यं यस्य पुनर्गृह्यन्ते गुरोः टेः इत्येव प्लुत्या तस्य सिद्धम्। अर्थात ऐकारः अत्र गुरुः भवति, तस्य टेः अत्र तस्य गुरोः टेः, तो गुरोः टेः अर्थात गुरुः या भवति तस्य टेः इत्यर्थः। तस्य टेः अर्थात तत्रापि ऐकारे औकारे प्लुतः भविष्यति, तद्घटकस्य इकारस्य उकारस्य प्लुतः न भविष्यति। यतो गुरोः इत्यतः गुरोरण्तो अनन्तापि एकैकस्य प्राचां गुरुग्रहणं भवति। तत्र ऐ घटकः औ घटकः यः अकार इकारः उकारः सः गुरुः नास्ति। टेग्रिति ग्रहणेनापि तस्यैव ऐ इत्यस्यैव ग्रहणं। यथा देवदत्त इत्यत्र टे देवदत्त घटकः एकारः भवति, तथैव अन्यत्रापि सिद्धं भवति। एवं तदा उच्यते यस्यापि न गृह्यन्ते तस्यापि एष न दोषः। अर्थात वर्णैकदेशः वर्णग्रहणेन न गृह्यन्ते तत्रापि दोषः न भवति। क्रियते तन्यासेव, क्रियते तन्यास अर्थात एवं भूतः न्यासः क्रियते, अर्थात तद् ऐकारस्य औकारस्य प्लुत विधानं भवति। अतः अत्र दोषः नास्ति। तात्पर्यं किम्? एतस्य सम्पूर्णस्य विचारस्य इति स्पष्टतया अत्र व्याख्यानं तथा न प्रतीयते। भाष्यकारः अत्र अत्यन्त सूक्ष्मरीत्या एतस्य अयं विषयः अत्र प्रतिपादितः। अर्थात प्लुत इदुतो, अर्थात तत्र प्लुत ऐचः प्लुत विधाने इतो प्लुत विधानं न एवं रूपेण कश्चन नियमः करणीयः इति कश्चन प्रश्नः। तस्य प्रश्नविषये तत्र विचारः भवति। तत्र दोषः नास्ति। यत्यो गुरुरूपस्यैव टेः प्लुत विधानं भवति, गुरोरण्तोऽनन्तापेकस्य प्रचाम् अत्र दोषः नास्ति। एवं रूपेण तत् दोषः अपि वार्यते। अयं तत्र आक्षेपः तत्र समाधानं च तत्र वर्णग्रहणेन वर्णैकदेशः गृह्यन्ते इति पक्षमादाय वर्तते। अतएव द्वितीयः पक्षः अत्र साधितः यस्यापि न गृह्यन्ते तस्यापि एष न दोषाय क्रियते तन्यास एव। एतस्य किं तात्पर्यम्? अर्थात यस्य मते वर्णैकदेशः वर्णग्रहणेन न गृह्यन्ते इति पक्षः वर्तते, तस्मिन् पक्षेपि एतन्यासः क्रियते। कथं न्यासः क्रियते? तर्हि अत्रापि यतो हि तद्घटकः इकारः उकारः विवृततरः वर्तते, तेषां तथा ग्रहणेन ग्रहणमेव न स्यात्। अतः ऐकारस्य औकारस्य प्लुत विधानं स्यात्। तदर्थं किमपि भिन्नं कश्चन भिन्नः प्रयत्नः करणीयः नास्ति। एवं रूपेण यतो हि तत्र कैयटः तथैव प्रतिपादयति व्यपवृत्तेऽपि भागयोः विवृत्तत्वात् प्रयत्नभेदात् इकारोकाराभ्याम् अग्रहणात् अच्त्वाभावात्। यतो इकारोकाराभ्यां तस्य ग्रहणं भवति अच्त्वं न स्यात्, अच्त्वाभावात् तत्र दीर्घं न स्यात्। यतो हि दीर्घात् ह्रस्व दीर्घ प्लुत विधानं कस्य भवति? अचः भवति।
उकारो झ्रस्य दीर्घ प्लुतः अनेन सूत्रेण हल तत्र ह्रस्व संज्ञा दीर्घ संज्ञा प्लुत संज्ञा कस्य भवति एकमात्रिकस्य अचः द्विमात्रिकस्य अचः त्रिमात्रिकस्य अचः अत्र अच्त्वमेव नास्ति अच्त्वेन तस्य ग्रहणमपि न भवितुमर्हति प्रयत्नभेदः अतएव तत्र प्लुताधिकारी न भविष्यति फलतः अच्त्वं कुत्र वर्तते ऐकारे वर्तते औकारे वर्तते तस्य प्लुत विधानं भविष्यति न तत्रापि न कश्चन दोषः अपरोपि कश्चन आक्षेपः भवति यथा वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति पक्षः वर्तते यतो हि अयमेव पक्षः साम्प्रतं प्रचलति यत्र दोषाः समाधानं च दीयते तुल्य रूपे संयोगे द्विव्यंजन विधि न स्यात् तुल्य रूपे संयोग इत्यस्य किं तात्पर्यम् यः वर्णः पूर्वमागतः स एव वर्णः पुनरुच्चरितः भवति चेत् तत्र द्विव्यञ्जनाश्रयः विधि न प्राप्स्यति यतो तस्य वर्णे एकत्वमेव वर्तते स एव वर्णः वर्तते भिन्नः वर्णः नास्ति तो भिन्नवर्णाभावात् व्यञ्जन द्विव्यञ्जनत्वं कथं तत्र स्यात् तत्र एकमेव व्यञ्जनं वर्तते कुत्रायं दोषः तुल्यरूपे संयोगे द्विव्यञ्जनाश्रय विधिर्न सिद्ध्यति कुक्कुटः पिप्पलः पित्तम् अत्र कुक्कुट इत्यत्र कुघटकस्य उकारस्य प्लुत विधानं भवति गुरुमादाय संयोगे गुरु इति सूत्रं वर्तते तो संयोगे परे ह्रस्वस्यापि गुरु संज्ञा भवति इति रीत्या गुरोरनितोऽनन्तापेकैकस्य प्राचाम् इति सूत्रेण कुक्कुटः पिप्पलः पित्तम् इत्यत्र प्लुत विधानं भवति अत्र कुक्कुट इत्यत्र ककारद्वयम् पिप्पल इत्यत्र पकारद्वयम् पित्तम् इत्यत्र तकारद्वयम् तो तकारद्वयेपि तकारत्वं तु एकमेव वर्तते सैव तकारः पूर्वं वर्तते सैव तकारः पश्चात् वर्तते अतः यदा एकः एव वर्णः वर्तते तो वर्णद्वयाश्रितः यः विधि स कथं सिद्ध्यति अतः तत्रापि कश्चन नियमः करणीयः तुल्य रूपे संयोगे द्विव्यञ्जनाश्रय विधिर् न सिद्ध्यति यदा वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति पक्षः वर्तते तस्मिन् पक्षे कुक्कुटः पिप्पलः पित्तम् इत्यत्र एकः एव यस्य पुनर्गृह्यन्ते तस्य द्वौ ककारौ द्वौ पकारौ द्वौ तकारौ यस्य मते तत्र वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति रीत्या अत्र यस्य पुनर्गृह्यन्ते अयं पक्षः वर्तते तस्य मते द्वौ ककारौ भवता द्वौ पकारौ भवता द्वौ तकारौ भवता तर्हि तत्र तादृशं संयोगमादाय संयोगे गुरु इति सूत्रेण ह्रस्वस्य गुरु संज्ञा भवति कु इत्यस्य पि इत्यस्य तेन तत्र गुरुतोऽनन्तापेकैकस्य प्राचाम् इति सूत्रेण तत्र प्लुत विधानं जायते अतः वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति पक्षे एवं भूतः कश्चन तत्र नियमः करणीयः येन तत्रापि दोषः न स्यात् कुक्कुटः पिप्पलः पित्तम् इत्यादिषु स्थलेषु अत्रोच्यते अयमपि दोषः नास्ति यस्यापि न गृह्यन्ते तस्यापि द्वौ ककारौ द्वौ पकारौ द्वौ तकारौ अर्थात यह यस्य सिद्धान्तः भवति वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते तस्य मतेपि अत्र द्वौ ककारौ द्वौ पकारौ द्वौ तकारौ भवतः कथम् अत्र भवतः यतो हि अत्र ककारद्वयं पकारद्वयं तकारद्वयम् आदाय सर्वत्र तत्र मात्रा कालः भवति व्यञ्जनं चार्धमात्रिकम् इति रीत्या व्यञ्जनद्वयम् आदाय तत्र मात्रिकत्वं तिष्ठति मात्रिकत्वसत्वात् तत्र किं जायते अत्र ककारद्वयं तिष्ठति यतो हि न च मात्रिकं व्यञ्जनमस्ति व्यञ्जनं मात्रिकं नास्ति
न च मात्रिकम व्यंजनम अस्ति। हाँ, तो अतः जब व्यंजनम मात्रिकम नास्ति अनुपदिष्टम यतो हि कथम नास्ति यतो हि व्यंजन तत्र मात्रिकम व्यंजनम कुत्रापि उपदिष्टमेव नास्ति। तो अनुपदिष्टम सत् कथम शक्यम विज्ञातुम यस्य उपदेशः एव नास्ति तस्य ज्ञानं कथं स्यात्। असच्च कथम शक्यम प्रतिपत्तुम यत् असत् वर्तते यस्य तत्र सत्यैव नास्ति तस्य ज्ञानं कथं भवितुमर्हति। यद्यपि तावत् अत्र एतत् शक्यते वक्तुं यत्र एतन्नास्ति अण सवर्णान् गृह्णाति इति तु कथं संयन्ता संवत्सरः यल्लोकं तल्लोकं यत्र स्थित अर्ण सवर्णान् गृह्णाति। पुनः अपि तत्र आक्षेपः भवति यद्यपि तावत् अत्र एतत् शक्यते वक्तुं यत्र एतत् नास्ति अण सवर्णान् गृह्णाति यत्र नास्ति तत् तस्यापि तत्र ग्रहणं भवति। तर्हि कुत्र अण् इति पदेन तस्य ग्रहणं भवति यस्य तत्र पाठः वर्तते। अन्यस्य कथं ग्रहणं स्यात्। तो हि तु कथं संयन्तः संवत्सरः यल्लोकं तल्लोकम् इति। तो अत्र अस्ति यतोहि तत्र यवलाद्विधाः अनुनासिका अनुनासिक भेद ये रूपेण वर्तते। तेन तत्र अनुनासिकस्य अनुस्वारस्य स्थाने तत्र अनुनासिकः यकारः वकारः लकारः भवति तत्र दोषः न जायते। अत्रापि मात्राकालः गृह्यते अत्रापि मात्राकालः गृह्यते न च मात्रिकं व्यञ्जनम् अस्ति। अतः व्यञ्जनस्य मात्रिकस्य सत्वात् अत्र अर्थमात्रिकम् एव व्यञ्जनं गृह्यते इति कृत्वा एतेषु पक्षेपि प्रत्येकं ककारे अर्थमात्रिकस्य सत्वात् तस्य पारद्वयस्य पाठात् उभयोः पृथक् पृथक्तया ग्रहणं क्रियते। तेन द्विव्यञ्जनाश्रयः विधिः तत्र भवति। फलतः तत्रापि तत्र गुरुं मत्वा दीर्घ तत्र प्लुतादिकार्यं सिद्ध्यति। एवं रूपेण तथा व्याख्यानं भगवता भाष्यकारेण सम्यक्तया प्रतिपादितम्। अनेन विचारेण किं ज्ञायते। अनेन विचारेण इत्थमेव ज्ञायते कुत्रापि सन्ध्यक्षरेष्वपि वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति पक्षः यद्यपि अय्यौ इत्यत्र कथञ्चित् ग्रहीतुं शक्यते तथापि तत्र प्रयत्नभेदात् तेषां तत्रथा ग्रहणं न भवति। ऋकारविषयेपि कश्चन दोषः नास्ति यतोहि तादृश सम्यक् समाधानं ऋतः नोणो भवति छन्दस्य विग्रहात् एवं रूपेण तत्र यौ विभागेन भगवता भाष्यकारेण सर्वं साधितम्। अनेन आयातं यत् पृथक्तैव एतेषां समेषाम् एवं इत्यत्र एवु इत्यस्य अयौच् इत्यत्र अयु इत्यस्य एतेषां पृथक्तया सर्वेषाम् उपदेशः एव मुख्यं वर्तते। तथापि तत्र वर्णैकदेशः वर्णग्रहणेति पक्षोऽपि यद्यपि सिद्धान्तपक्षः नास्ति वर्णैः वर्णदेश वर्णैकदेशः वर्णग्रहणे न गृह्यन्ते इत्येव पक्षः सम्यक्तया उचितः प्रतिभाति। यद्यपि पक्षद्वयमपि साधितं भगवता भाष्यकारेण किन्तु यः वर्णैकदेशः वर्णग्रहणे न गृह्यन्ते इति यः पक्षः स एव सिद्धान्तपक्षः भाष्यसम्मतेन प्रतीयते इति वक्तुं शक्यते। तत् अत्रैव विरम्यते। तत्र अग्रिमदिने हैवर्टिसूत्रविषये पाठः भविष्यति। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।